शिव्याय च नमो भूत्याय च वश्वन्त्याय च नमस्तु च विद्युत्याय
वास्तव्याय च वास्तुताय च नमशोभाय च रुद्राय च नमस्ताम्राय च रुद्राय च नमः संगाय च वसुमदये च नमः मुग्धाय च भीराय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ते च कृशे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस् नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च पूज्याय च नमः याय च वार्त्याय च नमः प्रदरणाय चोत्तरणाय च नमः आधात्याय च नमः षट्याय च मेढ्याय च नमः शिखत्याय च प्रभाख्याय च नमः हिरण्याय च प्रभद्याय च नमः किदंशिनाय च शयनाय च नमः कबन्धिने च पुलस्तने च नमो गोप्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमस्ताह्याय च गगनेताय च नमो अघृषण्याय च गभेद्याय च नमः पानुंसद्याय च रजस्याय च नमः सृष्ट्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः भूम्याय च सूर्म्याय च नमः पर्याय च वर्णसद्याय च नमो बहुरमाणाय चाभिप्रते च नमः आकिदते च प्रकिदते च नमो वक्रिकेभ्यो देवानागुंतये भ्रो विक्षीणकेभ्यो नमो कुचन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीभक्केभ्यः शिवारुद्रस्य पेषदीतयानो मृढजीवसे इमागं रुद्राय तमसे कमर्थिने क्षयद्वीराय प्रभरामहे मजम् कदानसमसद्युपदे चतुष्पदे विश्वं भुक्तं ग्रामे अस्मिन् कदातुरम् मृगानो रुद्रातमामेष्प्रतिक्षयद्वीराय तमसा विधेमते यश्चन्द्रयोश्चमनुरायजे पिता तदस्यामतमरुद्रप्रणीतो मानो महान्तमतमानो अद्धकं मानमुच्छन्तमतमानक्षितम् मानो वधीकृतरम् क्रियामानस्तनुगोरुद्ररीरः ಮಾನಸ್ತೋಹೇತಮೇಮಾನಾಧಿಮಾನೋ ಅನ್ಯಂತ್ರೇಣೋ ಮಹೇಶೋಮನಸೂರ ಶ್ರೀರುದ್ರಾಜ ವಿಶ್ವಂ ಪ್ರಜಮಾಸ
Thanks for watching. Subscribe our channel, press bell button for update videos, like and comment our videos.